सावधान, आपके जीवन की सभी परेशानियां, बाधाएं और शत्रु अब नष्ट। यदि मंत्र नहीं सुना तो अपनी ही समस्याओं में। सोमवार के पावन दिन काल भैरव जी महाराज का यह अद्भुत मंत्र जाप करने से जीवन की हर समस्या समाप्त हो जाती है। यह कोई साधारण मंत्र नहीं, बल्कि शक्ति, सिद्धि और सुरक्षा प्रदान करने वाला मंत्र है। अगर आप इसे सुन रहे हैं तो समझ लीजिए कि आपके दुर्भाग्य के दिन खत्म होने वाले हैं और सौभाग्य आपके द्वार पर दस्तक दे रहा है। काल भैरव जी महाराज अपने भक्तों की हर संकट से रक्षा करते हैं। वे तंत्र मंत्र, जादू टोना, शत्रु बाधा, भूत प्रेत और हर बुरी शक्ति को नष्ट कर देते हैं। इस मंत्र का 108 बार जाप करने से जीवन की सभी समस्याएं खत्म होती हैं। अगर आप स्वयं जाप नहीं कर सकते तो इस मंत्र को अपने मोबाइल, टीवी या स्पीकर पर लगातार चलाकर रखें। चाहे आप घर में हों, दुकान पर हों या किसी भी कार्य में व्यस्त हों, इस मंत्र की ध्वनि आपके चारों ओर सुरक्षा कवच बना देगी। 7 दिन तक इस मंत्र को सुनते रहिए और देखिए कैसे आपके शत्रु परास्त होंगे, तंत्र मंत्र और बुरी शक्तियों का असर खत्म होगा, दुर्भाग्य हटकर सौभाग्य आने लगेगा और आपकी मनोकामनाएं पूरी होने लगेंगी। अगर आप जीवन की हर समस्या से मुक्त होना चाहते हैं, अगर आप काल भैरव जी की असीम कृपा पाना चाहते हैं तो इस वीडियो को अभी लाइक करें और चैनल सब्सक्राइब कर लें। जो लोग इस मंत्र को सुनते हैं और आगे बढ़ाते हैं, उनके जीवन से हर प्रकार का कष्ट मिटने लगता है। अब हम शुरू करते हैं काल भैरव अष्टकम का 108 बार पाठ। जय श्री महाकाल, जय श्री काल भैरव। ॐ बं भैरवाय आपदुद्धारणाय शत्रुनाशं कुरु स्वाहा। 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 ॐ बं भैरवाय आपदुद्धारणाय शत्रुनाशं कुरु स्वाहा।